నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ శ్రీరామనవమి శుభాకాంక్షలు శ్రీరామనవమి రోజు శ్రీరామాష్టక పారాయణ చేసి శ్రీరామచంద్రుడి కరుణాకటాక్షాలకు పాత్రులవుదాం శ్రీరామాష్టకాన్ని శ్రీరామనవమి రోజు ఉదయాన్నే పఠించడం ద్వారా సర్వకష్టాలు తొలగిపోయి సుఖశాంతులతో ఉంటారు శ్రీరామాష్టం सुग्रीवमित्रं परमं पवित्रं सीताकलत्रं नवमेघगात्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं सततं नमामि संसारसारं निगमप्रचारं धर्मावतारं ऋतभूमिभारं सदा विकारं सुखसिन्दुसारं श्रीरामचन्द्रं सततं नमामि लक्ष्मीनिवासं जगतां निवासं, निवासं लङ्काविनाशं भुवनप्रकाशं भूदेववासं शरदिन्दुहासं श्रीरामचन्द्रं सततं नमामि मन्दारमालं वचने रसालं गुणैर्विशालं हतसप्ततालं क्रव्यादकालं सुरलोकपालं श्रीरामचन्द्रं सततं नमामि वेदान्तगानं सकलैः समानम् ऋतारिमानं त्रिदशप्रदानं गजेन्द्रयानं विगतावसानं श्रीरामचन्द्रं सततं नमामि श्यामाभिरामं नयनाभिरामं गुणाभिरामं वचनाभिरामं विश्वप्रमाणं कृदभक्तकामम् श्रीरामचन्द्रं सततं नमामि लीलाशरीरं रणरङ्गधीरं विश्वैकसारं रघुवंशहारं गम्भीरनादं जितसर्वमादं श्रीरामचन्द्रं सततं नमामि कले कृतान्तं स्वजने विनीतम् सा मेपगीतं मनसा प्रतीतं रागेण गीतं वचनादतीतं श्रीरामचन्द्रं सततं नमामि श्रीरामचन्द्रशवराष्टकं त्वं मयोरितं देवि मनो विशुदये पठन्ति शृण्वन्ति गृणन्ति भक्ता ते स्वीया कामां प्रलभान्ति नित्यम् इति श्रीरामाष्टकं सम्पूर्णम्